सावित्रीबाई फुले पुणे विद्यापीठस्य संस्कृत विभागं सहर्षं सविनयं च प्रस्तौति पुनर्निर्माणम्। कियान् कालः व्यतीतः अधुनापि जलं न आगतं। प्रातः कालस्य सर्वं कार्यम् अवशिष्टम्। मया पाकोऽपि न सज्जीकृतः, किन्तु अदितिः साहाय्यार्थं वर्तते इति चिन्ता तु नास्ति। सत्यं, गुणवती युष्मती अदितिः। तस्याः अन्तिमसत्रस्य परीक्षा समाप्ता किम्? न भोः, इतोपि मासः अवशिष्टः। अध्ययने गृहकार्ये च दत्तचित्ता सा। रे उमाकान्त, उमां विहाय अद्य एकाकी एव आगता त्वं? तव श्रीमती स्वपितृगृहं गता किम्? न पितृवे, कण्ठवेदनया गृहे एव विश्रम्यते तया। निरन्तरं वटवटायते तया कर्कशध्वनिना इति कण्ठवेदना तु स्वाभाविकी एव। केन उच्यते इदं? तथा किमपि नास्ति। मदीया उमा मधुरभाषिणी, गायने अपि सा तीव्रस्वरं कदापि न स्पृशति। कथं कर्कशध्वनिरिति उच्यते? नवीनता नवदिनानि एव। प्रेम विवाहस्तु अचिरस्थायी। युवयोः अपि प्रेम विवाह खलु? किमर्थम् अभद्रं भाषसे? उमाकान्त, सत्वरम् आगच्छतु। चायं वाञ्छामि भोः। आम्, आगतोऽहम्। पिष्टकानि अपि आनयतु। अस्तु अस्तु, आनयामि। मधुरभाषिणी। अम्ब गच्छामि अहं। मया कार्यालयार्थं प्रस्थीयते। अद्य पाथेयपात्रं मास्तु, सत्वरं गन्तव्यं मया। अरे शाकं सिद्धमस्ति। केवलं रोटिकाः पचनीयाः। 5 निमेषेषु करोमि। पूर्वं वक्तव्यमासीत् त्वया। मास्तु, अद्य अहं बहिः एव भुञ्जे। ओ, विलम्बायते। साधयामि। अनन्त, किं वदामि अस्मिन् विषये? किं भोः, कथं मध्ये आगच्छसि? पितृभे, भवत्सु वार्तालापे रते मम घटः पूर्यत। अहो, महान् कालः व्यतीतः। आक्रामकता मास्तु। ज्ञातं किल? पितृभे, किं व्यर्थं रट्यते? का आक्रामकता अत्र? भवत्या एव कारणं कलहायते। कविते शृणु। आदौ ज्येष्ठैः सह कथं वर्तितव्यम् इति जानीहि। अम्ब, किमभवत्? पश्य इमां कविताम्। आवली विखण्ड्य मध्ये अवतीर्णा, पुनः उच्चैः मामेव भर्त्सयति। अकारणं नास्ति। एतासां वार्तालापे रते मया घटः अग्रे सारितः इति को मे दोषः? वदतु। आवलीखण्डानां दोषाय एव। परं घटं संस्थाप्य केवलं स्यूतम् आनेतुम् उपरि गतासि। कुतः वा आवलीखण्डनं? कुतः सत्यं भाषसे? किन्तु स्तम्भ, कविते अहं मातरि विश्वासिनी। नोच्यते कदापि अलिकं तया। तथ्यं कथय, क्षमां च प्रार्थ्यस्व। अदिति, अहं तु सत्यमेव। सत्यं कथयसि उत आप्ते महोदयं गत्वा वृत्तं निवेदयामि? सः कुर्यात् अग्रे यथेष्टं। सखी, अस्तु, अत्र गच्छ। सः वाचालः सर्वथा न अनुगन्तव्यः। तस्य मुखरता त्रस्यते माम्। तस्य उपालम्बवचांसि को वा शृणुयात्? पितृव्ये, त्यज। क्षन्तव्यः। पुनः न करिष्ये तथा। आवल्यां तिष्ठामि। हा? अस्तु, वयं सर्वे भवनवासिनः कुटुम्बिनः खलु? आपत्काले वयमेव मित्राणि भूत्वा परस्परं सहैभूतः। अम्ब, मया दुग्धम् आनीयते। नूनं गुणवती विवेकिनी च अस्ति। गुणवती।
तत्तु पूर्वतनमासस्य परं गतमासस्य इतोपि अवशिष्टम्। अहम् अग्रिममासे सर्वम् अवशिष्टं दास्यामि। शीघ्रातिशीघ्रं ददातु। अयि अदिति, क्व प्रस्थिता? अद्य मया पूरणपोलिकः पक्वः। ताः सवितापुत्री दातुं गच्छामि। तर्हि स्पृशा परीक्षायाम् उत्तीर्णा भविष्यति किल? किमपि श्रूयते? तदनन्तरम् अयि शृणु। पितृव्ये! अरे अदिती, आगच्छ, उपविश। न पितृव्ये, मया महाविद्यालयः गन्तव्यः। पूरणपोलिकाः पक्वाः मया इति प्रदातुं समागता। बहु उत्तमम्। अनन्ताय अतीव रोचन्ते पूरणपोलिकाः। तस्य कृते एव निर्मिताः। किमुक्तं? न किमपि। परं तेन अद्य शीघ्रं गतं, नो चेत् पाठ्यपात्रे दातुम् अशक्यम्। गतोपि? आम्, किमपि महत्त्वपूर्णं कार्यमासीत् इति शीघ्रं गतं तेन। अस्तु, चिन्ता मास्तु। सायं पुनः आनयिष्यामि तदर्थं पूरणपोलिकाः। न, मम तु अद्य उपवासः। सायम् एताः पूरणपोलिकाः एव वयं खादिष्यामः। अस्तु, अस्तु, साधये। अस्तु, पुनरागच्छ। किम्रे अनन्त बहुदिनानन्तरं दृष्टः। पितामहेन सह वक्तुं समयभावः इति भाति। न तथा पितामह, तथा किमपि नास्ति। कार्यालयकार्येषु किञ्चित् व्यस्तः आसम्। अस्तु भोः, इदमेव वयः युष्माकम्। अधुना एव रे पितामह, सावधानम्, उपविशतु। किञ्चित् जलं पिबतु। अयं भयङ्करकासः पुनः कथम् आरब्धः? किं भवान् समये औषधं खादति? पितामह, पितामह, किं निगूह्यते मत्तः? अनन्तारे औषधं समाप्तं। परम् आनयामि अहं। पार्श्वभवने वृत्तपत्रवितरणमेव अवशिष्टं, तत्समाप्य आनयामि औषधम्। पितामह, अद्य विरामः भवतु। भवतः मुखं म्लानं जातमस्ति। किञ्चित् विश्रम्यताम्। न भोः, कार्यम् अकृत्वा कथं साधये? तेनैव द्विवारं भोक्तुं शक्नोमि। पितामह, उपविशतु भवान्। अद्य अहं वृत्तपत्राणि वितरामि। किं मूढजातासि? अहं मम पौत्रेण कार्यं न कारयामि। तूष्णीं स्थित्वा कार्यालयं व्रज। मयापि पौत्रभावेन एव कथ्यते। अद्य अहं वृत्तपत्राणि वितरामि। अद्य तावत् मया विरामः न प्राप्यते। परं रात्रौ आवां चिकित्सालयं गच्छेव। तावत् विश्रम्यताम्। अनन्तारे विश्रम्यताम्। किं करणीयम् अस्य विषये? त्रस्तानां जनानां साहाय्यकारी भूत्वा स्वयं कष्टे निपतति। अस्तु, अहम् औषधं खादित्वा निद्रामि। नो चेत् पुनः मां तर्जयदयम्। राघव, आगच्छतु भोः। आगच्छतु भो खेलनार्थम्। आगच्छामि, शीघ्रम् आगच्छामि। सत्वरम् आगच्छ। अरे अनंत, प्रतिने भ्रातृजाया पक्वाः पूरणपोलिका अतीव स्वादिष्टा आसन् ननु? तूष्णीं तिष्ठ, तूष्णीं तिष्ठ। पुरणपोलिकाः किं मम भ्रातृजाया तान् कर्तुं पारयति?
अरे न तू उमया अपि तू भाविन्या भ्रातृजाया पक्वाः पुरणपोलिका पश्येन उमाकान्तं पत्नी प्रेमोगात् उमाकान्तेति नामान्वर्तं करोति प्रेमविवाहस्य अयं परिणामः अनन्त तदर्थमेव कथय एतादृशं विवाहशीघ्रतां न करोतु किमपि ज्ञातं किं ज्ञातं पर्याप्तं भोः समययापनं मास्तु अद्यतनः विरामः व्यर्थः मा भवतु चल अस्तु कन्दुकं क्षिप क्षिपामि अधुना हा क्षिप सम्यक् क्षिप भोः कान्त कान्त गृहमागच्छ मम पत्नी न उपासितव्या क्षमस्व कन्दुकं क्षिप उमे क्षिप अस्तु पश्य हा अरे अत्रापि पश्य भोः अद्य रात्रौ 9 वादने तत्रैव भोः पुत्र भो किमर्थं जागच्छेय अरे न त्वदत्तम् अपि तु भ्रातृजायायै आसीत् सन्देशः एवं वा शनैः भोः किं धातुकामः माम् अस्तु रे चल कन्दुकं क्षिप पश्य कल्वट महाभागा पुरुषेण बया गच्छेत् अनंत मृतोऽसि त्वं पलायितं धावन्तु कोऽयं मूर्खः केन मम वातायनमभिन्दत् अरे सामर्थ्यसति कृतः एहि अगोपैक्य आत्मानं कुटिलः धूर्तः कपटी कोऽस्ति तत्र अरे भीत्वा कुत्र पलायन्ते अत्र आगच्छत ममैव स्थाने अहि कुण्डलिवत् सर्वे स्थिताः अरे सदाशिव कीदृशम् आक्रोशः जय किमपि नास्ति भोः आगच्छतु आम् परं तव रौद्रावतारस्य कारणं तु कथय किं कथयामि एतत् नित्यमेव भवति एभिः उन्मत्तबालैः सन्त्रस्तोऽहं पश्य कथं मम वातायनमभिन्दत् एतस्य मूल्यं किम् एभिः गृहजनैः वा पूर्यत कियान् कोपः शान्तः भव अस्तु आगच्छतु उपविश सदा तावत् शीघ्रम् आहूतोऽहं सर्वं कुशलं किल आं सत्यं कथयतु सदाशिव हा कः आगतः अम्ब बहिः आगच्छतु भोः अजय कथं वर्तसे कति दिनानन्तरम् आगतः सदा त्वया पूर्वम् अवक्षतहम् एतस्मै प्रियं पाकं सज्जीकर्तुम् अशक्ष्यम् किमर्थं पितृवे किमर्थं तावत् कतिचन वर्षानन्तरम् आगतः किं पुनः त्वया प्रस्थीयते तिष्ठ चायं करोमि युवां वार्तां कुरुत सदा किं ते महत्त्वपूर्णं कार्यम् इति वद अजय शतसार्धैकशतवर्ष पुरातनभवनमिदं कस्मिन्नपि क्षणे अवसिदेत् अतः सर्वजनहिताय इमां भूमिं विक्रेतुं कामोऽहं त्वं तु प्रतिष्ठितः प्रथितयशः स्थपतिः गृहनिर्माणकर्ता च पुनः मम प्रियमित्रम् अतः अस्मै व्यवहाराय नान्यमुचितं मन्यः स्पष्टं वक्तव्यं चेत् त्वया इयं भूमिः अधिग्रहीतव्या इति मे प्रस्तावः
येषु दिनेषु मॉल नाम सकल सुविधायुक्तं महद आपणनिमित्तं भूमि अन्वेषणे आसम्। हम्म। न किमपि कारणं पश्यामि तव प्रस्तावं निराकर्तुम्। एतद् भवनस्य स्थानं तु प्रशस्तं मध्यवर्ति च। बाढं तर्हि करवावत् मम अभ्युपगमम्। अस्तु, परं ततः पूर्वं भवनस्थानां सर्वेषां लिखितानुमतिः प्राप्तव्या त्वया। आम्, तत्तु अहं कुर्यां। त्वं निश्चिन्तो भव। न कोऽपि प्रश्नः तर्हि। अग्रिमसप्ताहं यावत् सर्वाणि कर्गजपत्राणि सङ्कलय्य पुनर्मिलावः। आम्, भवतु। हा, केवलं मातरं तु न वदतु किमपि अस्मिन् विषये। तां विस्मितां कुर्मः, सत्यं नु? भवतु यथा तथा। अम्ब तदा अन्यत् सर्वं कुशलं किमजय? आनन्देन वर्तसे नु? आं पितृव्ये सर्वं साधु। किम् अभवत्? बाल्यकालं स्मरामि। बाल्यकाले मम मातुः अभावः भवत्या प्रेम्णा कदापि न अनुभूतः मया। भवत्या निर्मितं भोजनम् अहम् अद्यापि स्मरामि। भवन्तौ अपि कदाचित् गृहमागच्छेतां, महान् आनन्दः भवेत्। आगच्छेव कदाचित्, परम् अस्मिन् वार्धक्ये इदं भवनं त्यक्त्वा अन्यत्र कुत्रापि गन्तुं मनः न पुनः अतीव चलनवलनमपि न सम्भवति अस्मिन् वयसि। राघव राघव आगच्छतु भो। प्राणे पितामह स्वस्थः जातः। आगच्छामि, शीघ्रम् आगच्छामि। त्रिचक्रिका आहुता मया। चलतु पितामह, अत्रैव। कोऽयं कोलाहलः? किमपि नास्ति भो। एतेषां खलु अयं स्वभावः। लघुविषयेषु अपि उच्चैः आक्रोशं कृत्वा अन्येषां क्लेशम् उत्पादयन्ति। सदा किञ्चित् विचार्य वद। राणे भ्रातुः स्वास्थ्यं क्षीणं भवति इति दृश्यते। तस्य परिचर्यां कर्तुं कुटुम्बजनाः अपि न सन्ति। परन्तु चिन्ता मास्तु, भवनस्थयुवकाः तं चिकित्सालयं निश्चन्ति एव। भवतु, पुनर्मिलामः अग्रिमसप्ताहे। अग्रिमसप्ताहे? तस्य किमपि कार्यमस्ति अत्र, ततः तस्मात् आगच्छेत् सः। त्वं व्यवहारे दक्षो भव। अहं तु एतेषां हस्ताक्षरसङ्कलने। भवनस्य कर्गजपत्राणि ध्यानेन प्रेषयतु। हस्ताक्षरसङ्कलनम्? आट्यवरः इदं भवनं विक्रीणाति किम्? ओहो, सविते, ऐ सविते, दूरनियन्त्रकं न प्राप्यते। किञ्चित् अन्विषदेहि। तत्रैव भवेत् भोः। आगच्छामि। अत्रैव आसीत् दूरनियन्त्रकं। भवान् नित्यमेव अवधानं दत्वा मम नाम्ना आक्रोशं करोति। सानन्तोऽपि तादृश एव। ऐ, किमर्थं व्यर्थं मम पुत्रं दूषयसि? भवान् जानाति किल, किम्? मध्याह्ने राणे पितृव्यस्य आरोग्यम् अकस्मात् प्रदुष्टं। तदानीं भवनस्य युवकैः अनन्तेन सह चिकित्सालयं प्रति नीतः। किं वदसि? अधुना कथं वर्तते तस्य आरोग्यम्? इदानीं स्वस्थः सः दिनद्वयानन्तरं गृहमागच्छेत्। अस्तु। अहो, मां वदतु, भवनस्य पुनर्निर्माणविषये आप्टेवरः भवता सह वार्तालापम् अकरोत् किम्? पुनर्निर्माणं? न भोः, कोऽयं नवविषयः।
इदं भवनं सः विक्रीणाति इति श्रुतम् अत्र नूतनभवनस्य विधास्यते अयि उत्तमं किल तर्हि पश्य अधुना अस्मदीयम् आधिकारिकं नूतनगृहं भवेत् इदं भवनं तु अतीव पुरातनं कियत्या सहजतया एव मुच्यते भवता एतेन गृहेण सह सम्बद्धाः कतिचन स्मृतयः अस्माकम् अत्रैव आवयोः संसारः आरब्धः अतः इतः दूरगमनं मया तु न शक्यते एतदकस्मात् जायते इति बहु कष्टकरं किन्तु सविते इदं गृहं विक्रीय तथा मम निवृत्तिवेतनेन यद्धनं सङ्कलितं भवेत् तेन वयं नूतनगृहं क्रीणीमः तेन अनन्तस्य भविष्यमपि सुकरं भवेदिति न चिन्तयसि किम् योग्यमुच्यते भवता भावनाविवशतया मया तथा न विचारितं तस्य विवाहविषये अपि अधुना चिन्तनीयमेव अहं सुशिक्षिताम् उद्योगिनीं च स्नुषामिच्छामि सर्वथा अनन्ताय शोभेत तादृशी मम जीवनं तु गृहकार्येषु मग्नं परं तया तथा न जीवनीयमिति मे मतिः तिष्ठ अपेक्षावलीं मा पठ यदि तेन स्वयमेव वधूश्चिता चेत् चिता भवतु तेन परं सा सुशिक्षिता तु भवेदेव पर्याप्तम् इतोपि कालः अस्ति तदर्थम् अस्मिन् विषये अनन्तरं चर्चां कुर्वः अधुना स्थानान्तरणविषये चिन्तनीयम् कौमुदीयामिन्यां स्फुरन्नक्षत्रं पतन् दृश्यते अम्बरे मनः गदति किं यद्नूतच्छब्दं भ्रम उत्पद्यते हृदये कदाचित् त्वं पादाभ्याम् आगता कदाचित् पादाभ्याम् आगता अदिति किं भोः कियान् विलम्बः नववादने मेलनं निश्चितमासीत् खलु अस्तु त्यज तत् किं जानासि इदं मया इदं कर्णभूषणम् इदं मया गतवर्षे उपायनी कृतं खलु तुभ्यम् इतोपि रक्षितं बहु सुन्दरं दृश्यते बहुदिनानन्तरं कालः प्राप्तोऽयं पश्य इदानीं केवलं त्वम् अहं निरवशान्तिश्च इतोपि कति दिनानि एवमेव रहसि मेलनम् आवयोः कतिचन दिनानि एव यदा मम पदोन्नतिः भवेत् तदा एतद् रहसि मेलनं न आवश्यकं तदा शिरः उन्नमय तव हस्तं मदहस्ते संस्थाप्य सर्वेषां पुरतः त्वां विवाहार्थं पृच्छेयं तदा दुर्भगेन पूर्वमेव अहम् अन्येन ऊढा भवेयम् अदिति किम् अभद्रं प्रलपसि कवितया उक्तं ते वरः इमं भवनं विक्रेष्यति येन अस्माभिः 2-3 मासाभ्यन्तरे इतः अपसरणीयम् किं कथयसि अदिति परम् एतस्याः घटनायाः तव विवाहेन को वा सम्बन्धः तस्यैव सम्बन्धः एतत् श्रुत्वा मम पितरौ मम विवाहं निश्चितवन्तः किम् तयोर्मतं यावत् गृहं वर्तते तावदेव कन्याविवाहः निर्वर्तनीयः किम् किमर्थं तावती त्वरा शृणु किमपि न निष्पद्यते अनेन सावकाशं वदामः अस्मिन् विषये न ज्ञायते किं त्वया समयाभावः आवयोः शृणु
शृणु शृणु शांता भव किं करणीयमधुना हा तव पदवी परीक्षायाः समाप्तौ आवां गृहे कथयिष्यावः किमर्थं व्यर्थविलम्ब किं मां वञ्चयसि अनन्तरं एतत् किं न किमपि वद भोः वद अये एकस्य कृते रक्तदानं कृतम् त्वं सर्वदा अन्येषां विषये चिन्तय आवयोः सम्बन्धे तु तव नास्त्यैव अदिति किमर्थं मूढैव प्रलपसि यावत् तव पदवी परीक्षाः न समाप्यते तावत् कथमयं विषयः ज्येष्ठानां पुरतः वक्तव्यः अदिति अदिति विश्वसि हि मयि आवयोः अनुरागे च आवयोः प्रीतौ च किमपि करिष्यावः अस्मिन् विषये वर्तसे नु मया सह वर्तसे नु अहं चलितुं जामिताम् अनुभवामि पादवेदना जायमाना किञ्चित् उपविशेयम् अये शतपदानि किं दशपदानि अपि अचलित्वा श्रान्तिः तव अहो भवान् तु अर्धदिनं कार्यरतः अर्धदिनं च व्यर्थं भवने अटन् तिष्ठति किन्तु अहम् आदिनं कार्यं करोमि एवं सत्यं भोः मम मातृगृहे अकार्यरतायां युवराज्ञी सदृशे जीविते मया अत्र किञ्चिदपि आनन्दः न प्राप्यते अस्मिन् लघुगृहे मम श्वासः अवरुध्यते उमे एवं किमर्थं भाषसे विवाहनिर्णयः तु आवाभ्यां मिलित्वा कृतः किल तर्हि संसारोऽपि द्वाभ्यामेव वहनीयः अग्रे किन्तु विवाहात् पूर्वं नैकाः स्वप्नाः दर्शिताः भवता परं उमे अहं सर्वथा प्रयते परं वृत्तौ न तावदश प्राप्नोमि त्वमेव उपायं कथय अधुना मया किं करणीयमिति कान्त पश्य एकवारं भवनविक्रयणे जाते धनं प्राप्येत पितरौ अपि आर्थिकसाहाय्यं करिष्यतः येन अन्यत्र बृहत् स्वकीयं गृहं क्रेतुं शक्नुवः शृणु मे पश्य हा। यद्यपि आपटेवरेण भवनं विक्रेतुं त्वर्यते हा। शृणु हा। तथापि वयं तं न अनुमोदामहे न जानामि लघुगृहमिदं मम आर्थिकपरिस्थितिरपि सामान्या किन्तु अग्रे गन्तुम् अन्यस्कन्धारोहणं नेच्छामि अतः उमे त्वं तव पितुः किमपि साहाय्यं न स्वीकरिष्यसि अहम् आत्मानं सिद्धं करिष्यामि भोः किं वाञ्छाम्यहं सुखस्य कतिचन क्षणाः अपि न मम भाग्ये मिथ्या आश्वासनैः विश्वासघातः कृतः भवता किं विश्वासघातः मस्तकं भ्रमितं वा तव किमर्थं वा सम्बन्धमिव जल्पसि मया भवता मतं न अनुमन्यते अहं पितृभ्यां सह अस्मिन् विषये विस्तारेण वदिष्यामि एव तावत् भवान् अपि मनः दृढीकरोतु वयम् इतः नूतनगृहं गमिष्यामः इति निश्चितम् उमे पर्याप्तमिदानीम् अलं विकथनेन आत्मानं कां भावयासि एतावन्ति दिनानि मया प्रेम्णा मौनेन स्थितं परम् इतः परं न तथा त्वया मद्वचनं पालनीयमेव भोः शृणोतु त्वम् अस्मिन् विषये अवधानवती मा भव किं करणीयमिति अहं वीक्षे
इदं भवनं विद्यतीति श्रुतं। गणराय, एतावती वर्षाणि तुभ्यमेव सर्वं कथयान् गतः एतावत्पर्यन्तम्। इतः परं निर्गमनं न जाने को इति। अस्मिन् वयसि गृहशोधनार्थाटनं कठिनमेव। आकाशपातः इव मयि। भवनस्य युवकाः मम चिन्तां वहन्ति, परं तेषु भारभूतः भवितुं नेच्छामि। सत्यं वदामि चेत् मम एतत् भवनं त्यक्तुं सर्वथा न मन्यते मनः। तव भवनमिदं मम मदीयम्। अतः स्ववस्तूनि स्वीकृत्य शीघ्रत्वेन निर्गच्छेत्। किं भोः सदाशिव, सर्वेषां हस्ताक्षराणि इतोपि न संगृहीतानि त्वया? न रे, परं ज्ञातं तु वर्तते सर्वैरपि। किं ज्ञातम्? अप्टेवर भवता अस्य व्यवहारस्य विषये किमपि न कथितम्। किमर्थं व्यवहारः ज्ञातव्यः? भवतः सम्बन्धः धनमूल एव। किं भोः खल्वाट महाराजः, एवं वञ्चनं तु एतस्य परीक्षेण। सविता पितृव्य, अनन्या पितृव्य, उमा उमाकान्ता, मधुरा मेघना, शोभा पितृव्य, सुरेश पितृव्य, आगच्छतु सर्वे, आगच्छतु, आगच्छतु, शीघ्रम् आगच्छतु भोः, आगच्छतु, आगच्छतु। हस्ताक्षरं कुरु। शृणोतु, यथा कथञ्चित् भवता इदं गृहं मोक्तव्यमेव। सामञ्जस्येन येषु पर्वतेषु हस्ताक्षराणि कुर्वन्तु इति उत्तमम्। इदं भवनं तु पुरातनं। पुनः मम मित्रं सदाशिव एतत् विक्रेतुमिच्छति। तिष्ठन्तु सर्वे। सर्वे निराक्रोशं हस्ताक्षरं कुर्वन्तु, अन्यथा वयम् अन्यमार्गानपि उपयुञ्जामहे। शृणोतु अप्टे महोदय, अयम् अन्यायः। पूर्वसूचनां विना एवं हस्ताक्षराणि स्वीकर्तुं न शक्यते। अयोग्यमिदम्। मया किं करणीयम् अथवा किं न इति त्वया न वक्तव्यमदिति। त्वया अधिवक्त्रीति अध्यस्त अकार्यमध्ये दर्विचालनं मास्तु। मत् अधीनमिदं वाडा नाम भवनम्। एतस्य किं करणीयम् इति ममैव अधिकारः। अप्टेवरः, मम पुत्री सत्यमेव कथयति। पश्यतु अप्टे महोदय, न्यायस्य भाषा एव करणीया चेत् इदं भवनम् इतोपि सुस्थितौ वर्तते। तस्य आयुर्मानम् इतोपि अधिकमेव। अजय महोदय, एतेन सत्यं गोपितं। केवलं स्वार्थपरायणेन असत्यकथनेन अस्मासु अपि अन्यायः एव क्रियते। आदिति सत्यं कथयति। अस्माकं सर्वेषां मतैक्यम् अनुमतिं च विना अप्टे महोदय कमपि व्यवहारं कर्तुं न पारयते। सदाशिव, त्वया तु भणितम् इदं भवनं सार्धैकशतवर्ष पुरातनं। सत्यं भोः, सत्यमेव। अहम् अस्माकम् अप्टेवाडा नाम भवनस्य मूलकर्कजाणां गौणवृत्तिः प्राप्ता। अप्टेवर, तव गोपनं व्यर्थम्। इतः परं यदि वयं प्रचोदिताः चेत् त्वयि एव अभियोगं चालयामः। एतत् किं सदाशिव? भोः जनाः अनभिज्ञोऽहम् अस्मिन् सन्दर्भे। सदाशिवेन सत्यं गोपयित्वा व्यवहर्तुम् अहं प्रेरितः। एतद् न उचितं सदाशिव। पुनः पितृव्ये अपि इदं सर्वथा न रोचते। शृण्वन्तु मद्वचनम्। एतत् किमपि नास्ति भोः, शृण्वन्तु मद्वचनम्। को अस्ति? कश्च अयं कोलाहलः सदाशिव? किमपि किम् अभवत्?
किं श्रूयते इदं मया? भोः सदाशिव, यैः तव एतावन्ति वर्षाणि साहाय्यं कृतं ते एव त्वया वञ्चन्ते। न एतद् अपेक्षितं त्वत्तः। किं मया इदमेव शिक्षितम्? पितामही, समीचीनं भवत्या आगतमिति। इदानीं भवती एव न्यायेन निर्णयं करोतु। मयि जीवितायां न किमपि अनिष्टं सम्भवेत्। सर्वे निश्चिन्ताः भवन्तु। अरे अनंत, त्वमत्र कथं? महोदय, अहम् अस्मिन्नेव आप्ते भवने वसामि। किम्? अनन्त पितामह, तात किम् अभवत्? क्षन्तव्योऽहम् अनन्त, क्षन्तव्योऽहम्। येन मम पुत्रस्य प्राणः रक्षितः तस्यैव आलयं भक्षितुं सज्जोऽहम्। किमुच्यते भवता? किमपि न ज्ञायते। दिनद्वयात् पूर्वं मम पुत्रस्य अपघातेन रक्तक्षये जाते सपदि रक्तदानार्थम् आगतो अयम् अनन्तः। अनन्त, तेन किमपि न उक्तम् अस्मिन् विषये। किं कथयसि महोदय? तद्दिने पितामहः अस्वस्थः आसीत् इति वैद्यालयं गतं। तदा आवयोः मेलनं जातं। तत्र अहं सारङ्गस्य साहाय्यं कर्तुं शक्तवान्। वयं सर्वे आप्तेभवनवासिनः सदा परस्परं साहाय्यते, सदा परस्परं भावयन्तः भवामः। सम्प्रति गृहसदनिका प्रभावेण मानवता, बन्धुता, स्नेहश्च न कदापि दृश्यते। अस्माभिः एव इदं भवनसंस्कृतिः संरक्षणीया, संवर्धनीया च। अहं तु मम कर्तव्यं कृतम्। इदं तु मम कर्तव्यम्। तावदेव, न कश्चित् विशेषः। अतिगुणवान् तव पुत्रः अनन्त, त्वया मम पुत्रस्य प्राणः रक्षितः। पुनः अनहङ्कारी भवसि। मास्तु, मास्तु तथा महोदय, मास्तु। क्षन्तव्योऽहम्। इदानीं प्रायश्चित्तं विना अहं स्वस्थः न तिष्ठेयम्। अहं सर्वेभ्यः नूतनगृहसम्कुलनिर्माणं करिष्यामि। किं सदाशिव, अनुमन्यते त्वया? अहं सत्यमेव स्वार्थकारणेन अन्धीभूतोऽहम्। अहं युष्माकम् अपराधी एव। यदि शक्यं तर्हि क्षम्यताम्। क्षम्यतां पितामह। किं पितृव्ये, सत्यं नु? अय्या अदिति, इतः परं तव तथा अनन्तस्य विवाहः कदापि न सम्भवति। किं? हे भगवान्! गुणवती, किं भोः अदिति, किं वक्तुकामा मेघना? अम्ब तत् पितृव्ये, आवाभ्यां यूयं सर्वे वक्तव्या एव आसन्। परं किम् अनन्त? किं सविते? पितृव्य, अहं किं सूचे? भवन पुनर्निर्माणात् प्राक् अस्मिन्नेव पुरातनभवने आदिति अनन्तयोः शुभविवाहः स्यात् तर्हि उत्तमम्। केवलं शोभा भगिनी तथा सुरेश महोदयस्य सम्मतिः आवश्यकी। धनञ्जय भ्रात, मां महोदय इति किमर्थम् उच्यते?
ईदृशः सद्गुणसम्पन्नः जामाता तु सर्वदा दुर्लभः लोके. अन्मन्यावहे आवामदितीनां चिदंबरम्. भूतमेतत् परिवर्तमाने एतस्मिन् काले युवाशक्तिः वस्तुकेन्द्रिता अभवत्, किन्तु अस्माकं भवनस्य एषा युवाशक्तिः वस्तुतः प्रशंसनीया. एते प्रदर्शितायाः समयसूचकतायाः कारणात् एव वयं सङ्कटात् मुक्ताः अभवाम. अस्मिन् सङ्कटसमये अदिति अनन्तयोः रूपेण मम गणेशः अस्माकं सहायार्थम् आगतः. चिन्ता मास्तु, अन्ते सर्वं कुशलं जातम् इति गणेशस्यैव इमे कृपाशीर्वादाः. अस्तु, आदौ अदिति अनन्तयोः विवाह, अनन्तरं